समर्पयामि। ओम देवचित्वा सविदुः प्रसवेस्मिनोर्बाहुभ्यां पोषणो हस्ताभ्याम् भगवदेशाम्ब सदा शिवाय नमो नमः। पादयोः पाद्य हस्त्यर्घ्यमुखे आत्मनीयं सर्वाङ्गे स्नानं जलं समर्पयामि। पयः स्नानम् पयः पृथिव्यां पयोगदीपयो दिव्यन्तरिक्षे पयोधाः पयस्पतेः प्रतिशः सन्तुभजं भगवदेशाम्ब सदा शिवाय नमो नमः। पयस्नानं समर्पयामि। पयस्नानान्ते आत्मनीयं दूरात्मनीयं जलं समर्पयामि। दधिस्नानम् दधिग्राभुरो अकारे खण्डोणतब्बादिनः सुरभिलो मुखाकरप्रण आयो गुङ्खितारिखत भगवदेशाम्ब सदा शिवाय नमो नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते आत्मनीयं दूरात्मनीयं जलं समर्पयामि। घृतस्नानं घृतं निमिक्षे घृतमस्य जो निघृते श्रितो घृतमस्य धाम समापः माद स्वाहा घृतं मृगभवक्षे अभियं मा भगवदेशाम्ब सदा शिवाय नमो नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते आत्मनीयं दूरात्मनीयं जलं समर्पयामि। मधुस्नानं मधुपातारितायते मधुकरं निषिन्धवः माघ्रेर्णः सन्मोघदेः मधुमिकमुतोकसो पार्थिवगोङ्गजः मधुज्योरस्तुनः वेदा मधुमान्नो वनस्पतिर्मधुमान् असु माधुर्गाभो भवन्तु नः। भगवदेशाम्ब सदा शिवाय नमो नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते आत्मनीयं दूरात्मनीयं जलं समर्पयामि। शर्करास्नानम् ओम अपाग्मुरसमुदमयसग्निं सूर्ये सन्तग्निं समाहितं मा अपाग्मुरञ्जो रसतम्बो गृह्णातमुपयामग्रहीतो स्वादिष्टं गृह्णाम्ये घरेजो निरिन्द्राजवादिशतमं मा भगवदेशाम्ब सदा शिवाय नमो नमः। शर्करास्नानं समर्पयामि। शर्करास्नानान्ते आत्मनीयं दूरात्मनीयं जलं समर्पयामि। पञ्चामृतस्नानम् पंचभ्यः सरस्वतीमपि यज्ञसुरोदसः सरस्वती तु पञ्चधासो देशे भवत्सरितः भगवदेशाम्ब सदा शिवाय नमो नमः। पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्ते आत्मनीयं दूरात्मनीयं जलं समर्पयामि। गन्धोदकस्नानम् त्वाङ्गन्धर्वघनस्नानमृत्वाप्यस्पदे त्वामोघदे सोमो राजा बुधवालक्ष्मादमद्यातः भगवदेशाम्ब सदा शिवाय नमो नमः। गन्धोदकस्नानं समर्पयामि। भस्मोदकस्नानम् त्रायुघं जमग्नेः दशवशत्रायुघं मा जत्सेवेहृतरायुघं तन्नो वसुत्रायुघं मा भगवदेशाम्ब सदा शिवाय नमो नमः। भस्मोदकस्नानं समर्पयामि। भस्मोदकस्नानान्ते सर्वशुद्धोदकस्नानम् ओम शुद्धबालः सर्वशुद्धबालो मणिबालसाश्रिणः चेतः चेताख्यो रुणकेरुद्राय पशुपतये करुणाजामा सौद्रानभूरूपाः पार्जन्याः गङ्गे च यमुने चैव गोदावरे सरस्वती सिन्धुकामेरे स्नानार्थं प्रतिगृह्यताम् भगवदेशाम्ब सदा शिवाय नमो नमः। सर्वशुद्धोदकस्नानं समर्पयामि। देवशिर्वा सविदुः प्रसवेस्मिनोर्बाहुभ्यां पोषो हस्ताभ्यां मा
भगवतेषां सदाशिवाय नमो नमः। वस्त्रोपवस्त्रं समर्पयामि, वस्त्रान्ते रक्तसूत्रं समर्पयामि, आत्मनीयं द्वैरात्मनीयं जलं समर्पयामि। जय शिव शंकर जय गंगाधर करुणाकर कर तार हरे। जय कैलासी जय अविनाशी सुख राशि सुख सार हरे। जय शशि शेखर जय डमरूधर जय जय प्रेमागार हरे। जय त्रिपुरारी जय मदहारी अमित अनंत अपार हरे। निर्गुण जय जय सगुण अनाम निराकार सा